महर्षि वेद विज्ञान अकादमी अहमदाबाद, महर्षि सांदीपनी राष्ट्रीय वेद विद्या प्रतिष्ठान उज्जैन, and Sri Bhagavad Vidyapeeth Sola, Ahmedabad have jointly organized Samveda Parisamvad on 21st, 22nd and 23rd January 95 in Kalpataru Prasad Hall of Sri Bhagavata Vidyapeeth Sola. Dr. Mandan Mishra presided over this three-day Parisamvada along with Pandit Sridhar Vasishtha of Sandipani Rashtriya Ved Vidya Pratishthan Ujjaina. Samaveda Pandits of Gujarat state, learned scholars, eminent professors and exponents of the classical Indian music actively participated in this seminar. Samagana, chanting of Sama as per our ancient Indian Vedic tradition, is preserved in three recensions known as Jaiminiya, Ranayaniya and Kauthumiya at present age. Samagana was presented as the introduction to each session and Pandits were equipped. Samagana were also requested to sing various Gana in pensive mood in solitude. We humbly present the recorded Saman to you. Shri Manjunathan Shrauti from Mysore of Karnataka state will present Samavediya Rudri and Vedic Shantipatha as per South Indian tradition. Aja Braja Braja Va Adna Ayu Om Shipavate Mishanchanaha Areba Dhatvadutchunam Braja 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 Patih Prathivi Ya Apangretang Pi Jain Va Ti Braja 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 Uva Ye Abraja Ye Abraja Ye Abraja Havu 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 Shukram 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 Yutvan Vaya Va Dhahi
यं शुक्रो आया मायिताय गन्तासि सुन्वातो गृहीहा आहुहावुहावो शुक्रं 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 शुक्रा औहो ये शुक्रं ये शुक्रं ये शुक्रम् आहुहावुहावो चन्द्रं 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 चान्द्रं चन्द्रं चान्द्रं चन्द्रं चान्द्रं चन्द्रं चान्द्रं चन्द्रं चान्द्रं चन्द्रं चान्द्रम् अत्राह घोरामान्वा आता नामत्वष्टुरापाये चाया इत्था चन्द्रमासो गृहीहाय आहुहावुहावो चन्द्रं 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 चान्द्रं चन्द्रं चान्द्रं चन्द्रं चान्द्रं चन्द्रं चान्द्रं चन्द्रं चान्द्रं चन्द्रं चाद्रा औहो ये चन्द्रं ये चन्द्रं ये चन्द्रं हुं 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 ओ ओ ओ हं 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 ओहा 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 औहोय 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 इन्द्रन्नरो नेमधि ताहवन्तायि वयो बृहत् वयो बृहत् वयो बृहत् विभ्राष्टये विधर्मणे विभ्राष्टये विधर्मणे विभ्राष्टये विधर्मणे यत्पारियाः यूनजा तायि धियस्ताः यत्पारियाः यूनजा तायि धियस्ताः यत्पारियाः यूनजा तायि धियस्ताः सत्यमोजः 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 रजस्सुवः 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 शूरोनृषा ताशवा सश्च कामायि शूरोनृषा ताशवा सश्च कामायि शूरोनृषा ताशवा सश्च कामायि भद्रं सुधा
भद्रं सुधा भद्रं सुधे शमूर्जम् इशमूर्जम् इशमूर्जम् गोमताय व्राजेभा जातु वह्नाः गोमताय व्राजेभा जातु वह्नाः गोमताय व्राजेभा जातु वह्नाः बृहद्यशः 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 दिविदाधेहस दिविदाधेहस दिविदाधे आहुवा वागीडासुवो बृहद्वा आहुहावुहा आवो आयिहि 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 या आयिहि या आयिहि या आसावो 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 आयाम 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 नामः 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 किट किट इन्द्रन्नरो नेमदिता हवान्तायि यत्पार्यायुनजते धिया ताः शूरो नृषाता शवतश्च कामायि आगोमतिव्रजे भजातु वान्ना मनाहोयि प्राणाहोयि चक्षुर्होयि श्रोत्रांहोयि घोषाहोयि व्रतांहोयि भूतांहोयि पानांहोयि चित्तांहोयि धीतांहोयि सुवार्होयि ज्योतायर्हो औहो हावो राजा ओवा राजा ओवा राजा ओवा अग्निर्मूर्धादि वाहका कूत पतिः पृथिवी या आयाम अपाङ्ग्रेतांसि जायिन् वाति हावो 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 राजा ओवा राजा ओवा राजा
तस्या जगातो ज्योति ब्राजा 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 वा आया रुचा हरिण्या पुनानः विश्वा द्वेषां तितरति तायुग्वाभिः सूरो नातायुग्वाभिः धारा पृष्ठस्य रोचते पुनानो आरुषो हरिः विश्वा आयद्रो पापार्यात्यर्क्वाभिः सप्तास्ये विरत्वाभिः ब्राजा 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 वा ये विश्वस्मै जगाते ज्योतिः ज्योता औहो इट इडा आवुस्वरता ब्रह्माणा इन्द्रम् माहयान्तो तैः अवार्दायान् अहयेह तावा श्लोकयाता आवो अभिस्वरता ब्रह्माण इन्द्रा माहयान्तो कैः अवर्धयान् अहयेहं तवा श्लोकाः हावुस्वरता स्वरतस्वराता नावत्ते रातं श्वायाता क्षू आवुस्वरता स्वरतस्वराता त्वष्टा वज्रं पुरुः ताद्यूमान्ता आवुस्वरता स्वरतस्वराता औहो स्वराता औहोयि शम्पादां मागङ्ग्राया शिणायि न काममव्रतो हिनोति न स्पृशते रयिमो इदा हावो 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 ते तूंस्तरा ते तूंस्तरा ते तूंस्तरा दुस्तरान् दुस्तरान् दुस्तरान्
रान् दानेन दानं दानेन दानं दानेन दानं हावो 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 अहमस्मि प्रथमजा ऋता या हावो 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 सेतुंस्तरा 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 दुस्तरान् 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 अक्रोधे न क्रोधम् अक्रोधे न क्रोधम् अक्रोधे न क्रोधम् हावो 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 पूर्वं देवेभ्यो अमृतस्य न हावो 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 सेतुंस्तरा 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 दुस्तरान् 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 श्रद्धया श्रद्धा श्रद्धया श्रद्धा श्रद्धया श्रद्धा हावो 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 यो मा ददाति तयिदे त्वमा वा हावो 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 सेतुंस्तरा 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 दुस्तरान् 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 सत्येनानृतम् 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 हावो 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 अहमन्नमन्नमदं तमामि हावो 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 वा एषा गतिः एषा गतिः एषा गतिः एतादामृतं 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 स्वर्गच्च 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 ज्योतिर्गच्छ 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 सेतुंस्तीर्त्वा चातुरा ॐ अतरुद्रसंहिता आवो नामद्वा रस्य रुद्रां होता राम स त्यजां रोदती
अग्निं पुरा तनयि त्नोरचित्तात् हिरण्यरू पामव सायि कारणो द्वा तद्वो गाया सूताये सा पुरोहोता यासा त्वा शय्यत गा औहोयि गा वायि नाशा औहो ये किने गाया सुतायित चा पूरो ता हाहो या तत्वा नायि संयद्गा नाशौ हौ उवा वा कायिनो हायि तद्वो गायतु ते तचाये पुरुहूताय सत्त्वाने पुरुहूता या सात्वा नायि संयत गौवा ओ वा नाशा तद्वो गायसुते सचाये पुरुहोताय सत्वनायि संयद्गावे ऐ हो नाशा कायिना औहो वा हावो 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 आजदोहम् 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 मोर्दानन्दायि वा अरातिं पृथिव्याः वैश्वानरां ऋता जातामग्नि ताविं सम्रा जामति
तिञ्जानानाम् आतन्नप्पा त्राञ्जना यन्ता देवाः हावो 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 आज्यदोहम् आज्यदोहम् आज्यदोहावो वा ये आज्यदोहम् ये आज्यदोहम् ये आज्यदोहा हावो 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 चिदोहम् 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 मोर्दानन्दाय वारा दिं पृथिव्याः वैश्वानरां रेता जातामग्नि काविं सम्रा जामति तिञ्जानानाम् आतन्नप्पा त्राञ्जना यन्ता देवाः हावो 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 चिदोहम् चिदोहम् चिदोहावो वा हावो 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 चोहम् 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 मोर्दानन्दाय वारा तिं पृथिव्याः वैश्वानरां रेता जातामग्निं काविं सम्रा जामति तिञ्जानानाम् आतन्नप्पा त्राञ्जना यन्ता देवाः हावो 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 चोहम् चोहम् चोहावो वा ये ऋतम् अधिपाताय मित्रापाताय क्षत्रापाताय स्वपाताय धनापाताय नामाः मन्युना वृत्राः सूर्येण स्वाराः यज्ञेन माघवा दक्षिणास्य प्रियाः तानो राज्ञा विषन्दाधारा वृषभस्त्वष्टा वृत्रेण शचीपातिरन्ने नागय पृथिव्यात्रीणि कोऽग्निना विश्वम्भूतमाभ्याभवो वायुना विश्वा
राजा अव्यापवता वषट्कारेण धाभाक्सो मे न सो पापासमित्या परमेष्ठी ये देवा दिविषादः ततेभ्यो वो देवा देवेभ्यो नामः ये देवा अन्तरिक्षासादः ततेभ्यो वो देवा देवेभ्यो नामः ये देवा पृथिवीषादः ततेभ्यो वो देवा देवेभ्यो नामः ये देवा अप्सुषादः ततेभ्यो वो देवा देवेभ्यो नामः ये देवा दिक्षुसादः ततेभ्यो वो देवा देवेभ्यो नामः ये देवा आशासादः ततेभ्यो वो देवा देवेभ्यो नामः आवज्यामि बाधन्वानो विते मन्युन्नायामति म्रीडतान्नयीह अस्मभ्यम् इडाभाय इदं विश्वं भूतं युयो आवो वा अधिपाताय मित्रापाताय क्षत्रापाताय स्वपाताय धनापाताय नामाः नम उत्तातिभ्यश्चोतन्वा नेभ्यश्च नमोनि शङ्गिभ्यश्चोपवीतिभ्यश्च नमोऽस्यभ्यश्च प्रातिददानेभ्यश्च नमः प्राविद्यभ्यश्च प्रव्यादिभ्यश्च नामः सरभ्यश्च सारिभ्यश्च नमः श्रीतेभ्यश्च श्रायिभ्यश्च नामस्तिष्ठभ्यश्च पातिष्ठभ्यश्च नमो याते च वियते च नमः पाते च विपाथाय च आवज्यामि वाधन्वानो विते मन्युन्नयामसि मृडतान्नयीह अस्मभ्यम् इडाभाग्य इदं विश्वं भूतं युयो आवो वा अधिपाताय मित्रापाताय क्षत्रापाताय स्वपाताय धनापाताय नामाः नमोन्नाय नमोन्न पतये काक्षाय च अवपन्ना दाय च नमो नमः रुद्राय धीरासादे नमः स्थिराय स्थिरधन्वने
नामः प्रतिपदाय च पतरिणे च नामः त्र्यम्बकाय च पर्दिने च नम आश्रा येभ्यश्च प्रत्याश्रा येभ्यश्च नमः क्रव्येभ्यश्च विरिम्भेभ्यश्च नमः संवृते च विवृते च आवज्यामि वाधन्वानो विदे मन्युन्नायामसे मृडतान्नयीहा अस्माभ्यम् इडाभा य इदं विश्वं भूतं युयो वा भाई त्रिवेदी अब सामगान कर रहे हैं। सावितरं घानियाख्यास्यामशिरो ब्रह्म ललाटं जौस्कन्द्रादित्या वसवत्तमुखमगनिर्जिह्वा सरस्वती य एवं वेद दुष्टुता दुरुपयुक्तानुनाधिकाञ्च ब्रह्म सत्यं च पातु माम् इति
ब्रह्मसतियं पातु माम् इति। of Howrah is well versed in Samagana with Gurjar pattern of Kausumiya school of Samaveda. In beginning, Pandit Harinayanji will present Purusha Sukta as Samagana. This will be followed by Setu Sama, Burot Sama and finally Vaidika Shanti Patha. अहम श्री हरिनारायण भट्टाचार्य कलिकाता नगरांतिक हावड़ा नगर वास्तव्य शांडिल्य गोत्र शांडिल्यातिक देवलेति त्रिप्रवरान्वित सामवेद कौथुम शाखाध्यायी इदानीं केचन साममन्त्राः मया पठ्यते। गणनाथ सरस्वती रविशुक्र बृहस्पति पंचैतान् संस्मरन् नित्यं वेदवाणीं प्रवर्तये। सामवेदाय नमः। हरिः ओम ऊहुवाः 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 सहस्रशीर्षा पुरुषाः सहस्राक्ष सहस्रापात भूमि अतियतिष्ठदाशाङ्गूलाम्
पादोऽस्य सर्वा भूता
हो वा यौ हो वा यौ हो वा ओ हो वा ईरा यौ हो वा यौ हो वा यौ हो वा ओ हो वा ज्योतिः यौ हो वा यौ हो वा यौ हो वा ओ हो वा हौ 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 तावानस्य महायिमा हौ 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 ततो ज्यायांश्च पुरुषाः हौ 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 ऊतामृतत्वसि येषा नाः हौ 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 जदन्नेनाति रोहाति हाउ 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 वा इट्टईरा हाउ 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 वा ततो विराड जायत हाउ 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 वा वीराजो अधि पुरुषः हाउ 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 वा स जातो अतियरिच्यत हाउ हाउ हाउ
वा ई हौ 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 अस्मिन् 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 नृणाय नृणम् नृणाय नृणम् नृणाय नृणम् निधाय माहे निधाय माहे निधाय माहे कायानश्चितरा ऊती सदाव्रे धासा कयाशचिष्ठा निधाय माहे निधाय माहे निधाय मा सुवर्ज्योति हौ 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 आज्यदोहम् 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 मूर्धानन्दाय वारतिं पृथिव्याः वैश्वानराम ऋत जातमग्निम् कविं सम्राट् जामति खिञ्जनानाम्
जानता देवाः हौ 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 आज्यदोहम् आज्यदोहम् आज्यदोहौ वा ए आज्यदोहम् ए आज्यदोहम् ए आज्यदोहम् इदानीं सेतुसाम गीयते हौ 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 सेतुस्तर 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 दुस्तरान्न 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 दानेन दानम् दानेन दानम् दानेन दानम् हौ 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 अहमस्मि प्रथमजा ऋता स्या हौ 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 सेतुस्तर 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 दुस्तरान्न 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 अकरोधेन करोधम् अकरोधेन क्रोधम् अकरोधेन क्रोधम् हौ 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 पूर्वं देवेभ्यो अमृतस्याना मा हौ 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 सेतुस्तर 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 दुस्तरान्न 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 श्रद्धया श्रद्धाम् श्रद्धया श्रद्धाम् श्रद्धया श्रद्धाम् हौ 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 जो मा ददाति स देवमा वाद हौ
हौ हौ से तू स्तर से तू स्तर से तू स्तर दुस्तरान्न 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 सतियेनानृतं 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 हौ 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 अहमन्नमन्नमदन्तमा स्वर्गच्छ स्वर्गच्छ ज्योतिर्गच्छ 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 से तू स्थिरत्वाच तुरा हरिः ओम्। इदानीं बृहत्सामस्वरूपं प्रकृतिगानानुसारेण गीयते। हरिः ओम्। औ होयि त्वामिद्धि हवामहाये सातौ वाजा
वा आस हरि ओम इदा विष्णु आयुश्चक्षुर्ज्योतिः औहो वा ईया उदुत्तमं वरुणपाशमा समात अवधमं विमध्यमाश्रथा अथादित्यव्रते वयन्ता वा अनाग सो अदितये सियामा हौ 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 आयुश्चक्षुर्ज्योतिः औहो वा ईया औहो वा त्रातारमिनरमविता रमीनराम हवे हवेषु हवांषु रमीनराम उवायिनु शकरं पुरुः तमीनराम ईदां स्वस्ति नो माघवा
वामदिव्यगानं गीयते शान्तिपाठरूपेण। काया नश्चायित्रा आभुवात ऊति सदावृधस खा औ हो हाय कया शचाय ष्ठयौ हो हुम्मा वारतो हाय कास्तवा सत्यो मा दानाम मा इष्ठो मात्सदन्ध साहं औ हो हाय दृढ़ा चीदा रुजौ हो हुम्मा वासो हाय आभि शूणा सा हीनाम आ विताजरायित्रेणाम औ हो हाय शता सियौ हो हुम्मा तायो हाय कयानश्चितर आभुवदूति सदा वृधः सखा कया शचिष्ठया वृत
पिता कस्त्वा सतियो मदानां मंहिष्ठो मत्सदन्धसः दृढाचिदारुजे वसु आविषु नः सखीनामविदाचरित्रेणां शतं भवास्यूतये स्वस्ति न इन्द्रो वृद्धशरवा स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु ॐ स्वस्ति नो बृहस्पतिर्दधातु ओमाप्यायन्तु ममाङ्गानि वाक् प्राणश्चक्षुश्रोत्रमधो बलमिन्द्रियाणि च सर्वाणि सर्वं ब्रह्मोपनिषदं माहं ब्रह्म निराकुर्याम् मा ब्रह्म निराकरोत् अनिराकरणमस्त्वनिराकरणं मे अस्तु तदात्मनि निरते ज उपनिषत्सु धर्मास्ते मयि सन्तु ते मयि सन्तु ॐ शान्तिः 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 हरिः ॐ। आचार्य श्री अतुल भाई त्रिवेदी अब सामगान कर रहे हैं।
विचक्रामायि त्रायि धानि दधायि पादाम् सामो हो दास्या पा औहोवा ए सुले अब अहमदाबाद के श्री यज्ञेश भाई जोशी सामगान प्रस्तुत कर रहे हैं। हरि ओम आदरदरूत समसृजो